शक्तिहीनं बुद्धिहीनं गणाधिप यत्पूजितं मयादेव परिपूर्णं तदास्तु मे। अनेन ध्यान आवाहनादि षोडशो उपचार पूजनेन भगवान् सर्वात्मक सर्वंपि महागणपति गौरी देवता दिव्य चरणार इंधार परमस्व अक्षोरं पात्रे विसृजेतु। लक्षं वेदि यान्तु देवाधना सर्वे पूजा माधाय पाठ्यवः इष्टकामानवसिद्ध्यर्थं शोभनार्थे पुनरागमनाय च। लक्ष्मी लघुं दशरथ अक्षभद्रं करोमि धाम भक्तरुद्रबन्धनं एवं महामः श्रीरत्नां जगज्जाले ओम भक्तन काले विक्षय आवदेव भक्तन दक्षे भक्तिरतः शिरोलिंगये सुष्ठवाल भस्त्रिः कथेवरें मदं विराजः हस्रोल्लारुद्दशः हस्रोदुषारश्रियः हस्रोधमिनो धारति धमिनो धारति विषम् धमिनो धारति वर्तमायुः सविता बच्चादाद सविता प्रसाद सविता धरस्ताद सविता रसमुद्देहं सर्वदां सर्वोदीर्घमायुः नमो नमो भाग्यस्य पादन्ते प्रत्ययः दन्तोऽहं वीरशयतीर्घायुधः यत्तं धीरमार्गो वत्तं योऽहमितावेव यशो अस्मे सुगतारज्ञे अमृतस्याहं दानवेनवले भवन्ते अश्विनं विस्फुटं वीरवन्तं सस्यहन्तायग्राहं एषा प्रथम दक्षिणकलशमादाय प्राक्कलशे किञ्चित् उदकं नेति दीर्घमायुधस्तु मनस्य बालीतां समाहितः प्रसन्नन्तु भवन्तः प्रधान शान्तिरस्तु पुष्टिरस्तु बुद्धिरस्तु अरुद्धमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वस्ति सुलं कर्मस्तु कर्म समृद्धिरस्तु पुत्र समृद्धिरस्तु योग समृद्धिरस्तु समृद्धिरस्तु धनदा समृद्धस्तु इष्टं समृद्धस्तु ईशान्यं बहिर्देशे अरिष्टदेशमस्तु हर्षे ईशान्ये समृद्धं सिद्ध्यतो यत्तन्तं तत्तु शुक्र अंगारक बुध बृहस्पति शनेश्वरः राहु केतु सोमसहितः आदित्यादि पूर्वोग्रह संवेग्रहपर्यन्तं श्रीकर्ण मुहूर्त जन्म नक्षत्र योगाभियन्तः नैत्या सिद्ध्यतो सामन्तु कोराणे सामन्तु शिवा ओषयन्तु शिवा हरस्तन्तु अहोरात्रे जोताम् उत्तरे शिवकर्मण्यविद्वस्तु उत्तरे काः महाविद्यस्तु उत्तरे शुभः सर्वे देवाचार्यन्ताम् आयुष्या गुरवः सर्वे ग्रहाभिजन्ताम् विषयश्च साधाचार्य योगयज्ञ नक्षत्रपर्यन्ताम् ब्रह्मच्च ब्राह्मणश्च पर्यन्ताम् ब्रह्मा विष्णु महेश
लोकलक्षणार्थं मांगल्यगौरीन्द्र पूजाख्यं कलकपरिच्छेदो ఆనందం పురుషను కళ్యాణం జరిగెను కళ్యాణం కమనీయం కళ్యాణం కమనీయం రమణీయ రూపుడు శ్రీరామచంద్రుడు కమనీయ కాంతులతో జానకి మాత కళ్యాణం కమనీయం అన్నానికి దత్తాంజనేయ స్వామి మహారాజుకి राधाय कामाय मत्तम कामेश्वराय महाराधाय ओम तद्ब्रह्म ओम तद्वायुः ओम तद्धात्मा ओम तत्सत्यम ओम तत्सर्वम ओम तत्प्रणः सामने नी सत्य अपने
शिवने अक्षराश्रम ज्ञानकालिक दातारे ब्रह्मांड विदार्य नाम जान रखन्ते रक्षो बले साधो हम पाप कर्माणां रक्षा ज्ञानकालिक दातारे ब्रह्मांड विदार्य नाम जान रखन्ते रक्षो बले साधो हम पाप कर्माणां बाबात्मा भावना साइमान जगदामेवा शरणा नास्ति तदेवं शरणं मम तस्मात्कारुण्यकारेण रक्ष रक्ष धर्मेश्वर रक्ष रक्ष गुरुवेश्वर रक्ष रक्ष भूतारारविन्द स्वामिनः आत्मरक्षां कृत्वा हत्कारान् मृत्युहानि सत्यमाचार्यामि साम्राभ्यां देवयामि नित्यं दर्शयामि मृतं साधयामि आन्देकानाहर्यामि अश्वानाहर्यामि गदानाहर्यामि समस्त प्राणेभ्यः भक्तेभ्यः भक्तेभ्यः संदेभ्यः नन्देभ्यः संदेभ्यः सर्वेभ्यः देवेभ्यः समस्तेभ्यः वेदां वर्तयामि यस्य तत्साव्याभक्त तथापेजा क्रियांशे लिङ्गं सम्पूर्णतां या विद्यारं देववक्तं आदि मांगरेणं శ్రీరాహీనం హస్తహీనం రామచంద్రప్రభో యద్వేదం మయాదేవ పరిపూర్ణం తదస్తుమే అసి శ్రీరామే పరాధి ఏభిర్ భద్రః అన్యోన్య సహాయేన సీతారామచంద్రాని క్రీడానేన కళ్యాణోత్తర పుత్ర పూజనేన భగవాన్ సర్వార్థః సమసి సీతారామచంద్ర स्वामिदेवता सुप्रीतो सुप्रमन्नो देवो भवतु कल्याण कल्याण येन प्रमेशनार्थस्तु सीतायुक्ताय जनार्दन इष्टकाम यातु जस्तो ओम शक्ति हरियावरंतराय जगद्गुरुस्याप्ति सर्वचरित्रै सर्वैर्यस्य अंगभूतु सर्वे जनाः श्रीनाभवन्तु ओद्रामणे सम्भुतु लोकाभृत्याभिनवन्तु सत्यप्रदाभ्यां परिवारेभ्यां गायेनागेन महीनेश ओद्रामणेभ्य वृत्ता सुखिनो भवन्तु हर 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 महादेव पार्वतीपते हर महादेव सीतारामेन्द्र भगवान की राजावेन्द्र भगवान की और भगवान की सत्य भगवान की सत्यानंद परमात्मा की
అద్దు పిన్ని ఆడుకుంటాను జయ హనుమ జయ హనుమ జయ జయ హనుమ ఓం శ్రీరామ జయ రామ జయ జయ రామ ఓం శ్రీరామ జయ రామ జయ ఆ తర్వాత ఆశీర్వాదం తీసుకోవాల్సిందిగా కోరుతున్నాను. ఆ క్యూలో ఉన్న వాళ్ళకి ఇవ్వండి స్వామి, కొద్దిగా జరగండి స్వామి.